प्रिय भक्तों, नवरात्रि के पहले दिन माँ दुर्गा के पहले स्वरूप देवी शैलपुत्री की पूजा होती है। पर्वतराज हिमालय के यहाँ पुत्री रूप में उत्पन्न होने के कारण इनका नाम शैलपुत्री पड़ा था। भगवती का वाहन वृषभ है। इनके दाहिने हाथ में त्रिशूल और बाएं हाथ में कमल सुशोभित है। देवी शैलपुत्री की पूजा करने से मूलाधार चक्र जागृत होता है, जिससे अनेक उपलब्धियां प्राप्त होती हैं। तो आइए इस चलचित्र के माध्यम से हम सभी मिलकर के बड़े ही श्रद्धापूर्वक देवी शैलपुत्री के मंत्र, ध्यान, स्तोत्र और कवच का पाठ करते हैं। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि। महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्यां महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रीङ्कार पातु वदने लावण्यां महेश्वरी हुंकार पातु हृदयं तारिणी शक्तिस्वघृत फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे। बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्ति स्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी। ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे। सर्वसिद्धिफलप्रदा। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमं दुर्गा त्रिनेत्रां पटाम्बरपरिधानां रत्नाकिरीटां नानालङ्कारभूषितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां तुगं कुचां कमनीयां लावण्यां स्नेहमुखी क्षीरमध्यां नितम्बनीं। प्रथमं दुर्गा त्वं हि भवसागरतारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदायिनीं सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं भुक्तिमुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रीङ्कार पातु वदने लावण्यां महेश्वरी। हुंकार पातु हृदयं तारिणी शक्तिस्वघृत। फट्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। इति श्रीदेवी शैलपुत्री स्तोत्रम् एवं कवचं सम्पूर्णम्।